तत्सवितुर्वरेण्यं भर्गो देवाः नमः। महामृत्युञ्जय मन्त्राहुतिः। ତାପରେ ମହାମୃତ୍ୟୁଞ୍ଜୟ ମନ୍ତ୍ରରେ 5 ଗୋଟି ଆହୁତି ଭଗବାନ ଶିବଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ। ॐ सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात् स्वाहा। इदं महामृत्युञ्जयाय इदं नमः। महाकाल गायत्री मन्त्राहुतिः। ॐ प्रखरप्रज्ञाय विद्महे महाकालाय धीमहि तन्नो श्रीराम प्रचोदयात् स्वाहा। इदं महाकालाय इदं नमः। ॐ सकलश्रद्धाय विद्महे महाशक्ते धीमहि तन्नो भगवती प्रचोदयात् स्वाहा। इदं भगवती गायत्री इदं नमः। ॐ भूर्भुवस्सुः जगन्नाथाय विद्महे ब्रह्मरूपाय धीमहि तन्नो दारु प्रचोदयात् स्वाहा। इदं जगन्नाथाय इदं नमः। ॐ भूर्भुवस्सुः बलदेवाय विद्महे हलधराय धीमहि तन्नो बलदेव प्रचोदयात् स्वाहा। इदं बलदेवाय इदं नमः। ॐ भूर्भुवस्सुः सुभद्राय विद्महे भद्ररूपाय धीमहि तन्नो भद्री प्रचोदयात् स्वाहा। इदं सुभद्राय इदं नमः। ॐ भूर्भुवस्सुः दुर्गे संसारसि विधिमशेषजन्तोः स्वस्ति स्मृतमतिमं शुभां ददासि दारिद्र्य दुःख भय हरिणिका त्वदन्या।